ॐ देवी कात्यायने नमः। चन्द्रहासोज्ज्वलकरा शार्दूल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छित मनोरथार्थ चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीतकरां शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोस्तुते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदा सक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वलकरा शार्दूल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छित मनोरथार्थ चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीतकरां शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोस्तुते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदा सक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता। काम बीजधारणी काम किं कुं कै कह ठह छह स्वाहा स्वरूपिणी। कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी। ललाटे विजया पातु मालिनी नित्य सुंदरी। कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना। कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं। स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां। वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां। मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां। कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं। कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां। स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालंकारभूषितां। सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोस्तुते। काम बीजा काम जपानंद काम बीज जपतोसिते। काम काम बीज जपदा सक्ता काम काम संतुता। कामकार हर्षणी काम धनदा धनमानसा। काम बीज जप कारणी काम बीज तप मानसा। काम कारणी काम मंत्र पूजिता काम बीज धारणी। काम किं कुं कै कह ठह छह स्वाहा स्वरूपिणी। कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी। ललाटे विजया पातु मालिनी नित्य सुंदरी। कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना। कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं। स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां। वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां। मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां। कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं। कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां। स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालंकारभूषितां। सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोस्तुते। काम बीजा काम जपानंद काम बीज जपतोसिते। काम काम बीज जब दासक्ता काम काम संतुता काम कार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तप मानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मां कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालंकारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोस्तुते। काम बीजा काम जपानंद काम बीज जपतोषिते काम काम बीज जप दासक्ता काम काम संतुता काम कार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तप मानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मां कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोस्तुते। पाटंबर परिधानां नानालंकारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोस्तुते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्री विश्वभर्त्री विश्वहर्त्री विश्वप्रीता विश्वाचिन्ता विश्वातीता कात्यायन सुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोऽस्तु ते। पाटंबर परिधानां नानालंकारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोऽस्तु ते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोऽस्तु ते। विश्वकर्त्री विश्वभर्त्री विश्वहर्त्री विश्वप्रीता विश्वाचिन्ता विश्वातीता कात्यायन सुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोऽस्तु ते। पाटंबर परिधानां नानालंकारभूषितां। सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायने सुते नमोऽस्तु ते। पाटंबर परिधानां नानालंकारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोऽस्तु ते। परमानंदमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोऽस्तु ते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिंता विश्वातीता कात्यायन सुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोसिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेरमुखी नानालंकारभूषितां मंजीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां। त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेर्मुखी शिवपत्नी कात्यायने सुते नमोऽस्तु ते। पाटम्बर परिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोऽस्तु ते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिन्ता विश्वातीता कात्यायन सुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोषिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। चंद्रहासोज्ज्वल करा शार्दुल वरवाहना कात्यायनी शुभं दध्यात् देवी दानवघातिनी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वंदे वाञ्छित मनोरथार्थ चंद्रार्धकृतशेखरां सिंहरूढ़ा चतुर्भुजा कात्यायनी यशस्विनीं स्वर्णवर्णा आज्ञाचक्र स्थितां षष्ठं दुर्गा त्रिनेत्रां वराभीत कराम शगपद्मधरां कात्यायन सुतां भजामि। पाटंबर परिधानां स्मेर्मुखी नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां त्रिवली विभूषित निम्रनाभिं कञ्चनाभां वराभयं पद्मधरा मुकुटोज्ज्वलां स्मेर्मुखी शिवपत्नी कात्यायने सुते नमोऽस्तु ते। पाटंबर परिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायन सुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति कात्यायन सुते नमोऽस्तु ते। विश्वकर्त्री विश्वभत्री विश्वहत्री विश्वप्रीता विश्वाचिन्ता विश्वातीता कात्यायन सुते नमोऽस्तु ते। काम बीजा काम जपानंद काम बीज जपतोषिते काम काम बीज जपदासक्ता काम काम संतुता कामकार हर्षणी काम धनदा धनमानसा काम बीज जप कारणी काम बीज तपमानसा काम कारणी काम मंत्र पूजिता काम बीज धारणी काम किम कुम कै कह ठह छह स्वाहा स्वरूपिणी कात्यायनो मुख पातु काम स्वाहा स्वरूपिणी ललाटे विजया पातु मालिनी नित्य सुंदरी कल्याणी हृदयं पातु जया भगमालिनी। ओम इति श्री देवी कात्यायने।